జై శ్రీరామ్ అండి ఇప్పుడు మనం భగవద్గీత ఆరవ అధ్యాయం ఆత్మ సంయమ యోగంలోని ముప్పై మూడవ శ్లోకాన్ని నేర్చుకుందాం ఈ శ్లోకాన్ని చిన్న చిన్న పదాలుగా చేసి నేను రెండుసార్లు చెప్తానండి మొదటిసారి మీరు విని రెండవసారి నాతో పాటు చెప్పండి యోయం యోయం ప్రోక్త प्रोक्ता साम्येन साम्येन मधुसूदन मधुसूदन एतस्याहं एतस्याहं न पश्यामि न पश्यामि चंचलत्वात् चञ्चलत्वात् स्थितिं स्थितिं स्थिराम् स्थिराम् योगः त्वया योगः त्वया योगस्त्वया एतस्य अहम् एतस्य अहम् एतस्याहम् एतस्या इ యోయం యోయం ఇక్కడ అయం ఇది ఈ గుర్తుంటే ఆ అండి అయం యోయం యోగస్త్వయా యోగస్వయా ప్రోక్ ప్రోక్ సామ్యేన సామ్యేన मधुसूदन मधुसूदन एतस्याहम् एतस्याहं न पश्यामि न पस्यामि चञ्चलत्वात् चञ्चलत्वात् स्थितिं स्थिरां स्थितिं स्थिराम् ఇప్పుడు ఈ శ్లోకాన్ని ఒక్కొక్క లైను నేను రెండు సార్లు చెప్తానండి ఇది కూడా మొదటిసారి మీరు విని రెండోసారి నాతో పాటు చెప్పండి యోయం యోగస్త్యా ప్రోక్త సామ్యేన మధుసూదన సామ్యేన మధుసూదన एतस्याहं न पश्यामि एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् चञ्चलत्वात् स्थितिं स्थिराम् इडु मलि योऽयं योगस्त्वया प्रोक्तः योऽयं योगस्त्वया प्रोक्तः सां येन मधुसूदन सां येन मधुसूदन एतस्याहं न पश्यामि एतस्याहं न पश्यामि स्थितिं स्थिराम् స్థిరాం ఇప్పుడు ఈ శ్లోకాన్ని నేను ఇరవై ఒక్కసార్లు చెప్తానండి మీరు కూడా నాతో పాటు చెప్పండి యోయం యోగస్త్వయా సామ్యేన మధుసూదన ఏత్యాహం పశ్యామి चञ्चलत्वात् स्थितिं स्थिराम् योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि योयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चिञ्चलत्वात् स्थितिं स्थिराम् योऽयं योगस्त्वया प्रोक्तः साम्येन येन मधुसूदन एतस्याहं न पश्यामि स्थिराम् योयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् योयं योगस्त्वया प्रोक्तः सां मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् योऽयं योगस्त्वया प्रोक्तः सां येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् योऽयं योगस्त्वया प्रोक्तः सां येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चिञ्चलत्वात् स्थितिं स्थिराम् योयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् योऽयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् योऽयं योगस्त्वया प्रोक्तः साम्येन येन मधुसूदन एतस्याहं न पश्यामि चिञ्चलत्वात् स्थितिं स्थिराम् योयं योगस्त्वया प्रोक्तः सां येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वात् स्थितिं स्थिराम् योयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चिञ्चलत्वात् स्थितिं स्थिराम् योयं योगस्त्वया प्रोक्तः साम्येन मधुसूदन एतस्याहं न पश्यामि चिञ्चलत्वात् स्थितिं स्थिराम् योऽयं योगस्त्वया प्रोक्तः सां मधुसूदन एतस्याहं न पश्यामि చంచలత్వాత్ స్థితిం స్థిరాం యోయం యోగస్వయా ప్రోక్తः సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాత్ స్థితిం స్థిరామ్ ఇప్పటివరకు మనం భగవద్గీత ఆరవ అధ్యాయం ఆత్మ సంయమయోగంలోని ముప్పై మూడవ శ్లోకాన్ని నేర్చుకున్నాం తిరిగి ముప్పై నాలుగవ శ్లోకంతో మళ్ళీ కలుద్దాం జై శ్రీరామ్ రామ హరే కృష్ణ